महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातरः जुहावा पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिम् विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनम् सर्वेभ्यः श्रोतृभ्यः मदीयाः प्रणामाञ्जलयः वितीर्यन्ते। वयं सर्वे श्रीमद्भागवतानुसन्धानम् इति नाम्ना प्रचाल्यमाने अस्मिन् ज्ञानयज्ञ कार्यक्रमे समवेताः स्मः। योऽयं कार्यक्रमः वेद वेदांत अध्ययन शोध संस्थानं नवदेहली संस्कृत भारती उत्तर क्षेत्रम् इत्येताभ्यां संस्थाभ्यां समायोजितः। तत्तादृशे कार्यक्रमे किञ्चिदिव मदीयां वाचं व्यापारयामि। अस्माभिः पूर्वेद्युः अयं विषयः चर्चितः समालोचितश्च आसीत्। विदुरं प्रति महामुनिः बादरायणस्य अर्थात् वेदव्यासस्य सखा इत्येव प्रसिद्धेन मैत्रेयेण श्रीमद्भागवत कथा श्राविता। तदभ्यन्तरे महामुनिः मैत्रेयः स्वगुरून् सर्वानपि स्मरति। यतः अस्माकं परम्परायां गुरोः महत्त्वम् अत्यन्तं दरीदृश्यते। केचन शिष्याः एवं भवन्ति, विद्यायाः प्राप्तये गुरूणां शुश्रूषां कुर्वन्ति, विद्याप्राप्तेः अनन्तरं गुरून् विस्मरन्ति। केचन शिष्याः पुनः गुरूणाम् अपमाननमपि कुर्वन्ति, अवमानमपि कुर्वन्ति, तिरस्कुर्वन्ति च। यथा एकया कयाचन नौकया नदीं वा समुद्रं वा तरामः। तरणकाले नौका चलति वा न वा, नौकायां रन्ध्रम् अस्ति वा न वा इति नौकायाः विषये अतीव श्रद्धा भवति। यदि पारं प्राप्नुमः तर्हि वयं सर्वेपि तां नौकाम् अवश्यं विस्मरामः। एषा एव स्थितिः लोके सर्वदा गुरूणां भवति। यदि इदानीं मया किञ्चित् निदर्शनम् अत्र प्रस्तुतं, तत् विदुरेणैव सूचितम्। विदुरनीतिः इति कश्चन भागः महाभारते प्रसिद्धः।
विदुरनीतौ एकः श्लोकः वर्तते, नावं विस्तीर्णकान्ताराः आचार्यात् शिक्षिताः शिष्याः यथा समुद्रस्य तरणानन्तरं सर्वेपि ते जनाः यथा नावं विस्मरन्ति, यथा वा कृतदाराश्च मातरं विवाहानन्तरं सर्वेपि मातरं विस्मरन्ति, एवं आचार्यात् शिक्षिताः शिष्याः शिष्याः आचार्यान् विस्मरन्ति। एवं केचन एव शिष्याः भवन्ति, किन्तु परम्परायाम् अस्माकं यः कोऽपि प्रक्रमः क्रियते तत्र आदौ भगवतः स्मरणं, गुरूणां स्मरणम् अवश्यं क्रियते। अतः एव खलु सर्वासां विद्यानां प्रारम्भे श्री गुरुभ्यो नमः हरिः ओम् इति वदामः। तत्र तेन सर्वेपि पूर्वाचार्याः स्मर्यन्ते। तदा एवमेव यदा विदुरः विस्तरेण पुनः प्रस्तुत्यर्थं मैत्रेयं पृच्छति, तदा मैत्रेयः स्वकीयान् सर्वानपि पूर्वाचार्यान् स्मरति। यथा मैत्रेयस्य गुरुः पराशरः, पराशरस्य गुरुः साङ्ख्यायनः, साङ्ख्यायनस्य गुरुः सनत्कुमारः, सनत्कुमारस्य गुरुः आदिशेषः, तस्यापि गुरुः सङ्कर्षणः। एवं परम्परा प्राप्तं श्रीमद्भागवत महापुराणम् अहं भवते उपदिशामि इति उपदेशाय प्रक्रमते। भगवान् सृष्टेः आदौ अप्सु भगवान् क्षेते, सृष्टेः आदौ भगवान् अप्सु क्षेते स्वापं करोति। अत एव भगवतः नाम नारायणः इति। तत्र नारायणः इति शब्दस्य विभागः एवं कर्तुं शक्यते, नारायणं, नारायणः। नाराः इत्युक्ते प्रलयकालीनाः याः आपः सन्ति ताः नाराः भवन्ति। आपो नारा इति प्रोक्ताः, आपो वै नरसूनवः, अयनं तस्य ताः पूर्वं तेन नारायण स्मृतः इति किञ्चित् वचनं। तर्हि नाराः इत्युक्ते प्रलयकाले विद्यमानाः आपः अर्थात् जलानि। ताः आपः एव यस्य शयनरूपेण वर्तन्ते सः भवति नारायणः। अतः एव तस्य नारायणः इति नाम अस्ति। एवं तत्र एवमेव वक्तव्यम्। आपः इति केवलं नाराः नाम आपः इति वदामः तर्हि सर्वेपि प्रायः जनाः नारायणाः भवन्ति। कुतः? सर्वेपि जले शयनं कुर्वन्ति खलु कदाचिदपि। तर्हि ते सर्वेपि नारायणाः भवन्ति वा? यः प्रलयकालीन जले शेते सः भवति नारायणः। तादृशः नारायणः स्वस्य योगनिद्रां परिसमाप्य सः यदा प्रपञ्चस्य सर्जनं करोमि पुनः इति चिन्तयति, तदा तस्य नारायणस्य नाभौ किञ्चित् कमलम् उत्पद्यते। यदा च कमलं विकसितं भवति तत्र कश्चन बालकः जायते। स च बालकः को वा मम पिता इति सर्वत्र पश्यति। भगवतः वीतिः
विलक्षणा भवति सर्वत्र। यतः वयं लोके पश्यामः, कश्चन पिता अस्ति, सः पुत्रः कदा वा जायते, कदा तस्य पुत्रस्य मुखम् अहं पश्यामि इति निरन्तरं चिन्तयति। यदा पुत्रः जायते तत्क्षणादेव पलायते पुत्रस्य मुखं द्रष्टुम्। एवमेव खलु स्थितिः लोके। किन्तु अयं नारायणः भगवान् लोकविलक्षणः पुरुषः, स्वस्य पुत्रः उत्पन्नः, सः यत्र कुत्रचन वैद्यालये न उत्पन्नः, स्वस्य नाभिकमले एव उत्पन्नः अस्ति। तथापि सः स्वस्य मुखं स्वपुत्राय न प्रदर्शयति। तर्हि यदि एकत्र पश्यामि मम पिता, मम पितरम् अहं न पश्येयम् इति विचिन्त्य सः बालकः चतुर्ष्वपि दिक्षु चत्वारि मुखानि धत्ते, तथापि भगवान् न दृश्यते, भगवतः दर्शनं तथापि न भवति। तदा सः बालकः पितुः आशयं जानन् स्वयमेव तपः करोति। तेन तपसा तुष्टः भगवान् बहुः कालात् अनन्तरं सः प्रत्यक्षो भवति। तदा स्वपितरं दृष्ट्वा पुत्रस्य चतुर्मुखस्य मुखात् इयम् उक्तिः बहिरागता, ज्ञातोऽसि मेद्य सुचिरान्ननु देहभाजां, न ज्ञायते भगवतो गतिरित्यवद्यम्, नान्यत्वदस्ति भगवन्नपि तत्त्वशुद्धं, माया गुणव्यतिकरात् यदुरुर्विभासि। सर्वेपि कथयन्ति भगवतः गतिः विचित्रा अस्ति, भगवतः दर्शनं न भवति। किन्तु तद्वचनं मिथ्यावचनमेव। यतः अहं तपश्चर्यया भगवन्तं साक्षात् इदानीं पश्यन्नस्मि। किन्तु कश्चन कालः तु अपेक्षते। सुचिरात् ननु देहभाजा, सुचिरादपि बहु कालस्य प्रयासेन भगवान् अवश्यं दृश्यते एव। भगवान् न दृश्यते, भगवतः ज्ञानं न कस्यापि जायते इति यत् वचनं वर्तते तद्वचनम् अवश्यं मिथ्यावचनमेव इति तस्य चतुर्मुख ब्रह्मणः अभिप्रायः अस्ति। सर्वेपि प्रायः एवमेव कथयन्ति। वयं लोके भगवतः विषये किञ्चित् वदामः, ते कथयन्ति भगवन्तं प्रदर्शयतु भवान्, अहं विश्वसिमि। भगवान् तादृशः पुरुषः नास्ति। यथा जू मध्ये कंचन मृगं वा पक्षिणं वा वयं दर्शयामः, पश्यतु अयम् एतादृशः अस्ति। भगवान् तादृशः नास्ति। भगवतः दर्शनं तु अवश्यं भवत्येव, तदर्थं प्रयासः करणीयः। अहं वर्षशतं यावत् तपश्चर्यां कृतवान्, अतः भगवान् मम प्रसन्नो भवतु इति अहं यदि चिन्तयामि तदा भगवान् प्रसन्नो न भवति, प्रत्यक्षो न भवति। भगवान् यदा चिन्तयति अयं मम भक्तः शतवर्षपर्यन्तं तपश्चर्यां कुर्वन् अस्ति,
अतः तस्य कृते मम दर्शनं ददामि इति यदि भगवान् चिन्तयति तदा भगवतः दर्शनं भवति। अपि च भगवतः दर्शनम् आभ्यां चक्षुर्भ्यां न भवत्येव। यतः स्वसहृत् अर्जुनोऽपि भगवन्तम् अनेन चक्षुषा न दृष्टवान्। भगवतः विश्वरूपं तदा एव सः दृष्टवान् अनेनैव स्वचक्षुषा न शक्यः अहं द्रष्टुम् इति कृत्वा दिव्यं ददामि ते चक्षुः इति यदा दिव्यं चक्षुः ददाति भगवान् तदा एव वयं भगवन्तं पश्यामः इति तु निश्चितं, किन्तु अस्मिन्नेव क्षणे पश्यामः। एवं रीत्या तपश्चर्यया वयं भगवन्तं पश्यामः इति वक्तुं वयं न प्रभवामः। यदा भगवान् इच्छति अस्य भक्तस्य कृते मम दर्शनं भवतु इति यदा भगवान् इच्छति तदा भगवतः दर्शनं भवति। तत्र तु निदर्शनं तस्य पुत्रः एव। साक्षात् स्वपुत्राय अपि भगवान् एवमेव खलु कृतवान्। तस्य तपश्चर्यया अहं प्रत्यक्षो भवामि इति विचिन्त्य सः प्रत्यक्षः अभवत्। तदनन्तरं सः स्वपुत्राय किञ्चित् दायित्वं ददाति। जगत्सर्जनं करोतु इति तस्य दायित्वं ददाति, आदिशति भगवान्। तदा चतुर्मुखः प्रार्थयते, तत् तादृशं सामर्थ्यं मम नास्ति। किमर्थम् एतादृशं दायित्वं मम कृते दीयते? तदा पुनः भगवान् कथयति, मा वेदगर्भगास्तन्द्रीं सर्ग उद्यममावह, प्रयत्नं तावत् करोतु। मां सम्प्रार्थ्य प्रयत्नं तावत् करोतु, सर्वमपि सिद्ध्यति। अस्य कृते पुनः किञ्चित् तपः करोतु भवान् इति भगवान् चतुर्मुखं प्रति आदिशति। तथैव कृतवान्। एवमेव मम सामर्थ्यं नास्ति, मया एतत् कार्यं न साध्यते न क्रियते इति यदा वयम् उपविशामः तथैव उपविशामः। किञ्चिदिव पारायणादिकं वा स्तोत्र जपादिकं वा यत्किञ्चित् कर्तव्यं, भगवतः अनुग्रहः सम्पादनीयः, प्रयासः करणीयः। नूनं यः प्रयासं करोति भगवान् तस्य साफल्यं ददाति इत्यत्र नास्ति संशयलेशः। किन्तु तत्र अहङ्कारः मास्तु। अहमेव एतत् कार्यं करोमि, मया एकेनैव एतत् कार्यं साधयितुं शक्यते, अन्येन न शक्यते इति तथा मा चिन्तयतु। प्रयासं करोतु, भगवतः अनुग्रहं तावत् प्रार्थयतां नाम, तेन च प्रयासेन प्रार्थनया च सन्तुष्टः भगवान् अवश्यम् अनुगृह्णाति। तदेव स्वपुत्राय अपि कथयति भगवान्। एवं विरिञ्चोऽपि तदा चक्रे दिव्यं वर्षशतं तपः। पुनः सः देवमानेन वर्षशतं तपः चक्रे। तदनन्तरं सः नवविध सृष्टिं कृतवान्। तत्र नवविध सृष्टेः आद्यस्तु महतः सर्गः गुणवैषम्यमात्मनः। प्रथमं महत्तत्त्वस्य सृष्टिः, तदनन्तरं द्वितीयस्त्वमः स्वहमस्तत्र, द्वितीया सृष्टिः अहङ्कारतत्त्वस्य सृष्टिः। यत्र च अहङ्कारतत्त्वे तत्र पञ्चभूतानि एवं दश इन्द्रियाणि तन्मात्राः एतत् सर्वम् अन्तर्गतं। यस्मात् अहङ्कारतत्त्वात् एतत् सर्वम् उत्पद्यते, तत् तादृशस्य
अहंकार तत्वस्य सृष्टिः द्वितीया सृष्टिः इति उच्यते। भूतसर्गः तृतीयस्तु तन्मात्र द्रव्यशक्तिमान् तृतीया सृष्टिः पंचभूतानां सृष्टिः। तत्र पंचभूतैः साकं तन्मात्राः पंचभूतानां गुणाः यथा आकाशस्य गुणः शब्दः, वायोः गुणः स्पर्शः, तेजसः गुणः रूपं, जलस्य गुणः रसः, पृथिव्याः गुणः गन्धः, तैः स्वकीयैः गुणैः सहितानि एतानि पंचभूतानि उत्पद्यन्ते। सा एव सृष्टिः तृतीया सृष्टिः। अपि च चतुर्थ ऐन्द्रियः सर्गः यस्तु ज्ञानक्रियात्मकः पंच ज्ञानेन्द्रियाणां पंच कर्मेन्द्रियाणां च यः सर्गः सः सर्गः चतुर्थः। एवं तदनन्तरं वैकारिको देवसर्गः पंचमो यन्मयं मनः। पुनः देवानां सृष्टिः एवं मनसः सृष्टिः। इयं सृष्टिः तत्र पंचमा सृष्टिः इति कथ्यते। तदनन्तरं षष्ठः सर्गः, षष्ठस्तु तमसः सर्गः। षष्ठः सर्गः, षष्ठा सृष्टिः तत्तु अज्ञानस्य सृष्टिः भवति। एवं रीत्या एतावत्पर्यन्तं यः षड्विधः सर्गः उक्तः सः वैकारिकः सर्गः इति एतं सर्गम् अथवा एतां सृष्टिं कथयन्ति। तदनन्तरं पुनः रजोभागात् भगवान् सृष्टिं करोति। सप्तमः मुख्यसर्गस्तु षड्विधस्थस्तु शांचयः। सप्तमः सर्गः अथवा सप्तमा सृष्टिः अस्ति। सः सर्गः षड्विधः भवति। वनस्पति, ओषधि, लता, त्वक्, सारा, वीरुधः, द्रुमाः। प्रायः एते सर्वेपि शब्दाः अस्माभिः पर्याय शब्दाः इव उच्यन्ते, किन्तु एते पर्याय शब्दाः प्रायः न भवन्ति। तत्र यदुच्यते वनस्पतिः, ओषधिः, श्रवणेन एकः विधः एव इति भाति। वनस्पतयः अपि वृक्षाः भवन्ति, ओषधयः अपि वृक्षाः भवन्ति, एवं रीत्या भवन्ति। किन्तु वनस्पतयः इत्युक्ते तेषु वृक्षेषु पुष्पं न भवति, पुष्पं न जायते, तथापि फलं तु उत्पद्यते। ते वृक्षाः भवन्ति वनस्पतयः। यथा अश्वत्थादयः वृक्षाः वनस्पतिशब्देन उच्यन्ते। अपि च ओषधयः इत्युक्ते फलं ददति, फलदानानन्तरं ते शुष्काः भवन्ति। यथा व्रीहयः, यत्र व्रीहयः उत्पद्यन्ते, तण्डुलाः उत्पद्यन्ते, तण्डुलानां दानानन्तरं ते शुष्काः भवन्ति, ते भवन्ति ओषधयः इति। तदनन्तरं लताः ज्ञायन्ते एव। पुनः त्वक्सारः इति कथयामः। येषां वृक्षाणां त्वचः बलिष्ठाः भवन्ति, अथवा त्वचः एव तत्र प्रधानाः भवन्ति। वृक्षे त्वचः एव प्रधानः भवन्ति। यथा वेणुवृक्षाः, वेणुवृक्षाणां त्वचः बलिष्ठाः, त्वचः एव तत्र प्रधानाः भवन्ति, ते भवन्ति त्वक्साराः इति। पुनः वीरुत्, वीरुत् इत्युक्ते हिंदी भाषायां पेड़ पौधे
कथनावसरे यत् पौधे इति उच्यते तदेव वीरुत् भवति। पुनः द्रुमाः, द्रुमाः इत्युक्ते तत्र पुष्पाणि अपि भवन्ति, फलानि अपि उत्पद्यन्ते। यथा आम्रवृक्षादयः वृक्षाः भवन्ति, ते सर्वेपि तादृशाः भवन्ति। एवं रीत्या तत्र वैलक्षण्यं तु अवश्यं विद्यते एव। तथा च अयं सप्तमः सर्गः। तदनन्तरम् अष्टमः सर्गः भवति चिरश्च अष्टमः सर्गः। प्राणिनां या सृष्टिः वर्तते सा सृष्टिः अष्टमा सृष्टिः भवति। तत्र विशिष्य तेषां नामानि अपि तत्र भवन्ति। गौः, अजः, महिषः, कृष्णः, सूकरः, गवयः, रुरुः इत्यादिरूपेण तेषां नामानि तत्र उल्लिखितान्यपि सन्ति। एतेषां वैशिष्ट्यम् एतदस्ति, अविदः भूरि तमसः। एतेषां तु ज्ञानं न भवति। यस्य मनुष्यस्य ज्ञानं नास्ति सः पशुः इति कथयामः खलु। तर्हि अविदः ज्ञानं न भवति। विशिष्य घ्राणज्ञाः भवन्ति। एते सर्वेपि घ्राणज्ञाः, अर्थात् घ्राणेन एव ते वस्तूनि पश्यन्ति। एतत् फलं वा, एतत् तृणं वा, एतत् पिण्याकं वा, एतत् पिण्याकं वा, एतत् सर्वं ते गावः गन्धेन पश्यन्ति इति किञ्चित् वाक्यं स्मर्यते। चक्षुर्भ्याम् इतरे जनाः चारैः पश्यन्ति राजानः। राजानः ये महाराजाः भवन्ति ते कथम् एतत् सत्यम् एतत् असत्यम्, अयं धर्मः अयम् अधर्मः इति कथं वा ते जानन्ति। ते चारान् प्रेषयन्ति। चारान् प्रेषयित्वा तत्र अनेन पुरुषेण किं धर्मः कृतः किम् अधर्मः कृतः इति निश्चयं कुर्वन्ति। अतः राजानः चक्षुर्भ्यां न पश्यन्ति, अर्थात् निर्णयं न कुर्वन्ति। ते चारान् प्रेषयित्वा चारैः ते निर्णयं स्वीकुर्वन्ति। ब्राह्मणाः वेदैः पश्यन्ति ब्राह्मणाः इति वर्तते। तदनन्तरं गावः गन्धेन पश्यन्ति। सर्वे अपि प्राणिनः घ्राणेन एतत् किम् एतद् वस्तु किम् इति ते निर्णयं कुर्वन्ति। चक्षुर्भ्याम् इतरे जनाः, मनुष्यादयः जनाः चक्षुर्भ्यां साधारणाः जनाः, राजेतराः जनाः, राजेतरे जनाः चक्षुर्भ्यां दृष्ट्वा एतत् अयं घटः अयं पटः इति निर्णयं कुर्वन्ति इति किञ्चित् वाक्यं स्मर्यते। तर्हि प्राणिषु अयं विशेषः गुणः अस्ति। ते घ्राणेन सर्वमपि निश्चिन्वन्ति इति तेषां वैशिष्ट्यम् अस्ति। अपि च अर्वाक् स्रोतस्तु नवमः इति कथयन्ति। नवविधा सृष्टिः उच्यते खलु। तत्र नवमः सर्गः अर्वाक् स्रोतः एकः विधः। अर्वाक् स्रोतः एकः विधः एव भवति। अर्वाक् स्रोतः इत्युक्ते ते मनुष्याणां सृष्टिः। रजोधिकाः, रजोगुणः एव एतेष्वधिकः भवति मनुष्येषु। कर्मपराः, कर्म कुर्वन्ति, दुःखे च सुखमानिनः। यत् दुःखम् अनुभूयते तदेव दुःखं सुखम् इति ते जानन्ति। मनुष्याणां सुखम् एतादृशं भवति इति तत्र सप्तमस्कन्ध भागवते एकवारं प्रतिपादितमस्ति। एवं प्रतिपादितमस्ति, कण्डूयनेन करयोरिव दुःखदुःखम्। देहे यदि कश्चन व्रणः जायते इति चिन्तयामः, तत्र कण्डूयनं भवति। तत्र कण्डूयन निवारणार्थं यदि पुनः वयं हस्तान्तरेण तत्र संघर्षं कुर्मः तदा सुखं प्राप्यते। यदा परित्यजामः
पुनः अत्यन्तं दुःखम् अस्माभिः अनुभूयते, सः व्रणः अत्यन्तं महान् भवति तदा। एवं रीत्या अस्माकं सुखं, मनुष्याणां सुखं एवं विधं भवति इति। अतः दुःखे च सुखमानिनः, ये ते मनुष्याः यत् दुःखम् अनुभवन्ति तदेव मया सुखम् अनुभवामि, अहं सुखम् अनुभवामि इति ते चिन्तयन्ति। एवं रीत्या नवविधा सृष्टिः उच्यते। पुनः दशमः इत्यपि कर्तुं शक्यते, अथवा पृथक् सृष्टिः, देवानां सृष्टिः पृथक् इत्यपि कथयितुं शक्यते। देवसर्गश्च अष्टविधः इति देवतानां तत्र सृष्टिं कथयन्ति। देवतासु पितरः, असुरः, गन्धर्व, अप्सरसः, सिद्धाः, यक्षाः, रक्षांसि, चारणाः, एते सर्वेपि अत्र अन्तर्भवन्ति। ये असुराः असुरजातौ उत्पन्नाः अपि दैवस्वभावं प्राप्नुवन्ति। यथा प्रह्लादादयः, सः असुरवंशे उत्पन्नः, अतः असुरः, किन्तु तस्य स्वभावः देवतानां स्वभावः अस्ति। तत् तादृशाः पुरुषाः अत्र असुरशब्देन उच्यन्ते। अतः कथं देवतानां सर्गे असुराः अन्तर्भवन्ति इति प्रश्नः मनसि मा भूत् इति स्पष्टं करोमि। तत् तादृशाः पुरुषाः एव अत्र अन्तर्भवन्ति। एवं रीत्या भगवता आदिष्टः चतुर्मुखः ब्रह्मा आदौ नवविधां सृष्टिम् अकरोत्। पुनः सः अविद्याम् अर्थात् अज्ञानं सृजति। तच्च अज्ञानं पञ्चविधं वर्तते। तत् कथं पञ्चविधम् इति चेत् ससर्जाग्रेन्धतामिश्रम् अथ तामिश्रमादिकृत् महामोहञ्च मोहञ्च तमश्चाज्ञानवृत्तयः। एतानि सर्वाण्यपि अज्ञानस्य प्रभेदाः इति वक्तुं शक्यते। तत्र तमः, मोहः, महामोहः, तामिश्रम्, अन्धतामिश्रम्, अज्ञानस्य एते प्रभेदाः। तमः इत्युक्ते अज्ञानं, तत् तस्मिन् विषये मम ज्ञानं नास्ति, तत् तमः भवति। मोहः भवति, ज्ञानम् उत्पद्यते किन्तु विपरीतज्ञानम् उत्पद्यते। सर्वेपि कथयन्ति खलु, शास्त्रे आदावेव एवं कथयन्ति, रज्जुं दृष्ट्वा सर्पः इति जानाति। एतद् भवति विपरीतज्ञानं। विपरीतज्ञानस्य अपरं नाम अस्ति मोहः, महामोहः। कश्चन पुरुषः आगत्य वदति, भोः भवान् सर्पं न दृष्टवान्, सा रज्जुः अस्ति इति कथयति। तदा एषः वदति, नैव नैव, सः सर्पः एव। तथा च यत् विपरीतज्ञानम् उत्पन्नं, विपरीतज्ञाने यः आग्रहः अस्ति खलु, सः उच्यते महामोहः। यदि पुनः कश्चन आप्तः पुनः पुनः तदेव वदति, नैव भोः सः सर्पः नास्ति, सा रज्जुः इति, तदा सः एवं चिन्तयति, माम् अयम् अज्ञानिनं मन्यते खलु इति विचिन्त्य सः स्वयं क्रोधं प्राप्नोति। किमर्थं पुनः पुनः तदेव कथयति भवान्? सः अवश्यं सर्पः एव इति तत्र क्रोधं प्राप्नोति खलु। तद् भवति तामिश्रम्। अन्धतामिश्रं नाम तस्मिन् विषये, अर्थात् यः उपदिशति तस्मिन् मारणान्तिकद्वेषः भवति, तद् भवति अन्धतामिश्रम् इति कथयन्ति। एवं रीत्या ज्ञानस्य अर्थात् अज्ञानस्य पञ्च प्रभेदाः, तमः, मोहः, महामोहः, तामिश्रम्, अन्धतामिश्रम्, एकैकमपि पूर्वस्मात् पुनः प्रबलं भवति। तमसः अपि मोहः प्रबलः, मोहादपि महामोहः, महामोहात् तामिश्रं, तामिश्रादपि अन्धतामिश्रं। तदनन्तरं
दृष्ट्वा पापीयसीं सृष्टिं अयो अज्ञानं मया सृष्टं खलु इति विचिन्त्य पुनः चतुर्मुखः तदानीं कांश्चन ऋषीन् सृजति। सनकः, सनन्दः, सनातनः, सनत्कुमारः इति एते महर्षयः। तान् महर्षीन् सः सृजति, तान् आदिशति। अहम् एतावत्पर्यन्तं सृष्टिं कृतवान्। अस्याः सृष्टेः अग्रे नयनं भवतां कार्यमस्ति। भवन्तः अपि सृष्टिं कुर्वन्तु इति यदा तान् चतुर्मुखः आदिशति, ते सर्वेपि कथयन्ति, वयं सृष्टिं न कुर्मः, वयं ब्रह्मचारिणः भवामः, निष्क्रियान् ऊर्ध्वरेतसः। सृष्टिं न कुर्मः, ब्रह्मचारिणः भवामः इति ते कथयन्ति। तदा पुनः एषा सृष्टिः अपि मम विफला जाता इति तस्य मनसि कश्चन क्रोधभावः उत्पन्नः। तदा चतुर्मुखस्य भ्रुवोः मध्यात् कश्चन पुरुषः उत्पद्यते। सः उत्पन्नमात्रः एव वदति, मम नामकरणं करोतु, अहं कुत्र वा वसामि, मम स्थानानि देहि। एवं रीत्या सः उच्चैः रोदिति, एवं ब्रुवन् एव सः रोदिति, रोदनं करोति इति कारणेन तस्य नाम रुद्रः इति तस्य नाम प्रसिद्धमस्ति। भवतु एकः पुत्रः तावदुत्पन्नः, तं प्रत्यप्य आदिदेश चतुर्मुखः भवान् सृष्टिं करोतु इति। सः सृष्टिं करोति। रुद्रगणान्, भीकरान् भयंकरान् रुद्रगणान् रुद्रदेवः सृजति। तदा चतुर्मुखः वदति, अलं प्रजाभिः सृष्टाभिः ईदृशीभिः सुरोत्तमा, एतादृशी प्रजा सृष्टिः मास्तु अलम् इति तम् आज्ञापयति। तदनन्तरं पुनः स्वयं एव दशपुत्रान् अनन्तरं सृजति। ते पुनः महर्षयः मरीचिः, अत्रिः, अंगिराः, पुलस्त्यः, पुलहः, क्रतुः, भृगुः, वसिष्ठः, दक्षः, दशमस्तत्र नारदः, दशमः एव नारदो महामुनिः इति तं कथयन्ति। तदा एव चतुर्मुखः ब्रह्मा स्वस्य चतुर्भिः मुखैः चतुरः वेदान् उच्चरति, चतुर्णां वेदानाम् उच्चारणं करोति। ते एव वेदाः ऋक्, यजुः, साम, अथर्वभेदेन प्रसिद्ध्यन्ति। अपि च तैरेव मुखैः सः उपवेदानपि सृजति। आयुर्वेदं, धनुर्वेदं, गान्धर्ववेदं, स्थापत्यवेदम् इति। स्थापत्यवेदम् इत्युक्ते शिल्पशास्त्रं, शिल्पशास्त्रमपि सृजति। तदनन्तरं एतावत्पर्यन्तम् एकैकस्मात् मुखात् एकैकस्य वेदस्य एकैकस्य उपवेदस्य उच्चारणं सर्जनं च कृतवान् चतुर्मुखः। तदनन्तरं मिलित्वा चतुर्भिः अपि मुखैः पञ्चमं वेदं किञ्चित् कृतवान्। इतिहासपुराणं च पञ्चमं वेदमीश्वरः। महाभारतम्, इतिहासपुराणं च सः तत्र उच्चारणं कृतवान् इति ज्ञायते। पुनः जगतः प्रपञ्चस्य सृष्टिः पुनः वैशाल्येन किञ्चित् कर्तव्यम् इति यदा चिन्तयति सः, तदा चतुर्मुखः स्वस्य देहमेव द्वेधा चक्रे, तत्र स्त्री पुरुष रूपेण स्वदेहम् एव द्वेधा चक्रे, ताभ्यां देहाभ्यां दंपती उत्पन्नौ। एकः स्वायंभूमनुः, स्त्री च शतरूपा। तर्हि एतादृशौ पुण्यदंपती चतुर्मुखस्य
देहात् अर्थात स्त्री पुं रूपेण विभक्तात् देहात् एकः पुरुषः स्वायंभुवमनुः स्त्री च शतरूपा देवी तत्र उत्पन्नौ तदनन्तरं तयोः स्वायंभूमनु मनु शतरूपा देव्योः पंच पुत्राः अर्थात पंच अपत्यानि उत्पद्यन्ते तत्र तिस्रः स्त्रियः द्वौ पुत्रौ आकूतिः देवहूतिः प्रसूतिः इति तिस्रः स्त्रियः उत्पन्नाः प्रियव्रतः उत्तानपादः इति द्वौ पुत्रौ अपि उत्पन्नौ एतस्याः सृष्टेः पूर्वम् अर्थात पंच अपत्यानाम् उत्पत्तेः पूर्वं कश्चन प्रसंगः जायते स्वायंभुवमनुं प्रति चतुर्मुखः आदिशति अस्मात् क्षणात् भवान् सृष्टिं करोतु भवतु इति पितुः आदेशं शिरसा वहन् स्वायंभुवमनुः अग्रे गच्छति किन्तु कुत्र वा सृष्टिः कर्तव्या इति तु न ज्ञायते यतः इयं भूमिः समुद्रे मग्ना आसीत् तर्हि कुत्र वा सृष्टिः कर्तव्या इति पुनः स्वपितरम् एव पृच्छति स्वायंभुवमनुः तर्हि समुद्रे मग्नाम् इमां भूमिं कथं वा अहं समुन्नेष्ये अस्य उद्धारः कथं वा भवेत् इति यदा चिन्तयति तदा चतुर्मुखस्य नासाविवरात् कश्चन लघुः जन्तुः बहिरायात यदा चतुर्मुखः पश्यति तदा सः वराहः इति सः जानाति चतुर्मुखः पश्यन्नेव अस्ति सः वराहः गजमात्रः प्रववृधे गजः इव सः प्रवृद्धः भवति स च वराहः तत्र हिरण्याक्ष नामकम् असुरं संहृत्य पुनः भूमेः उद्धारम् अकरोत् अतः अयमेव वराहः भूवराहः इति नाम्ना प्रसिद्धः इति कथयति तर्हि इदानीं भूमेः उद्धारात् पूर्वं सः हिरण्याक्ष नामकं कंचन दैत्यं संहरति हिरण्याक्षः कस्य पुत्रः हिरण्याक्षः कश्यप ऋषेः पुत्रः तदा विदुरः पृच्छति भोः कश्यप ऋषिः महातपस्वी पुण्यात्मा च अस्ति धर्मात्मा च अस्ति तत्तादृशस्य कश्यपस्य उदरे एतादृशः असुरः हिरण्याक्षः कथं वा उत्पन्नः किं वा कारणं तस्य इति यदा विदुरः पृच्छति तदा काञ्चन कथां श्रावयति मैत्रेयः एकस्मिन् दिने सन्ध्याकाले कश्यपः महामुनिः स्व आश्रमे एव सन्ध्यावन्दनादिकं कुर्वन् आसीत् तदा तत्र तस्य पत्नी दितिः आगच्छति सा वदति मम पिता दक्षः मया साकं भवते 13 कन्याः अदात् तत्र 13 अपि भवतः पत्न्याः सुखेन वर्तन्ते किन्तु मम एव अपत्यानि न सन्ति पुत्राः न सन्ति अतः मम पतिः भवान् अतः भवन्तं प्रार्थये अहं मम अपि पुत्राः भवेयुः तदा कश्यपः कथयति यदि पत्नी एवं काङ्क्षते
अथवा पत्न्याः मनसि काचित् आशा अस्ति चेत् तस्याः पालनं, तस्याः पूरणं, पत्न्याः आशायाः पूरणं पत्युः अवश्यं कर्तव्यं भवति। यतः कश्चन पुरुषः स्वस्य गृहस्थाश्रमधर्मं सम्यक् परिपालयति चेत् तत्र अवश्यं पत्न्याः दायित्वं वर्तते एव। पत्न्याः त्यागेन एव सः गृहस्थाश्रमधर्मं परिपालयति इत्यत्र नास्ति संशयलेशः। चतुर्ष्वपि आश्रमेषु शास्त्रे गृहस्थधर्मस्य एव तव गृहस्थस्य एव प्राशस्त्यम् उक्तम्। सर्वेपि कथयन्ति सन्यासिनः प्राशस्त्यमस्ति इति, किन्तु ततोपि प्राशस्त्यं मार्गान्तरेण यदि वयं पश्यामः तर्हि गृहस्थस्य एव वर्तते। यतः गृहस्थः एव सर्वेषामपि जनानाम् आश्रयदाता भवति। कश्चन ब्रह्मचारी अस्ति इति चिन्तयामः, तं स्वगृहे निवेश्य तस्य परिपालनं कर्तुं गृहस्थः एव प्रभवति। अन्यः कोऽपि गृहस्थः दरिद्रः वर्तते, तस्यापि आश्रयदाता श्रीमान् गृहस्थः भवति। सन्यासी तु सर्वत्र सञ्चरति, तस्य नाम एव परिव्राट् इति, परिव्रजति सर्वत्र। सः भिक्षां याचते गृहस्थानां पुरतः स्थित्वा। तर्हि सन्यासिनः कृते आश्रयदाता अपि अयमेव। वानप्रस्थस्तु वने भवति, तस्य चिन्ता नास्ति। तर्हि एवं रीत्या यथा मनुष्यस्य जीवनार्थं प्राणवायुः अत्यन्तम् आवश्यकः। कस्मिंश्चन दिने आहारः न लभ्यते चेदपि चिन्ता नास्ति, जलं न लभ्यते चेदपि चिन्ता नास्ति, प्राणवायुः एव न लभ्यते चेत् का स्थितिः तस्य मनुष्यस्य? तर्हि यथा वायुं समाश्रित्य तिष्ठन्ति सर्वजन्तवः तथा गृहस्थमाश्रित्य तिष्ठन्ति चतुराश्रमाः इति किञ्चित् वाक्यं महाभारते विद्यते। अतः गृहस्थधर्मः अत्यन्तं श्रेष्ठः। सः गृहस्थधर्मं यः कोऽपि पुरुषः गृहस्थधर्मं सम्यक् परिपालयति चेत् तत्र पत्न्याः दायित्वं, पत्न्याः त्यागः, पत्न्याः सेवा अत्यन्तम् आवश्यकम्। तर्हि तादृशी पत्नी यदि याचते, काङ्क्षते, तस्याः आशायाः पूरणं पत्युः अवश्यं कर्तव्यं भवति इति सः वदति। अवश्यं भवत्याः कृते अपि अपत्यानि, भवत्यामपि अपत्यानि उत्पद्यन्ते, किञ्चिदिव मुहूर्तं प्रतिपालय। यतः इदानीं सन्ध्याकालः प्रवर्तते। सन्ध्याकाले कानिचन कार्याणि निषिद्धानि भवन्ति। मैथुनादीनि कार्याणि तत्र सन्ध्याकाले निषिद्धानि भवन्ति। अतः कश्यपः महामुनिः कथयति, एषा घोरतमा वेळा घोराणां घोरदर्शना चरन्ति यस्यां भूतानि भूतेशानुचराणिः। अयं सन्ध्याकालः अत्यन्तं घोरतमः कालः। अतः अत्र काले आहारस्वीकारः, मैथुनम् इत्यादयः निषिद्धाः भवन्ति। अतः मुहूर्तं यदि भवति, प्रतीक्षते, सन्ध्याकालः अपगच्छति, तदनन्तरं भवत्याः आशायाः पूरणम् अहं करिष्यामि इति कश्यपः मुनिः कथयति। तथापि सा न मनुते। यतः किञ्चित् आभाणकं प्रसिद्धं खलु, कामातुराणां न भयं न लज्जा इति। तदा
दितिः कश्यपस्य वस्त्राणि आकर्षति। तस्याः आशां ज्ञात्वा दैवलीला इति मत्वा कश्यपः महामुनिः तया सह रमते। कश्यपः महामुनिः महातपस्वी अस्ति, तथापि समयस्य प्रभावात् तादृशः दुष्टः पुरुषः उत्पद्यते। तदा दितिः अनन्तरं लज्जिता सती पृच्छति, दिव्यदृष्ट्या एकवारं भवान् पश्यतु, अहं किं गर्भधारणं कृतवती वा न वा इति। कश्यपः दिव्यदृष्ट्या पश्यति, अवश्यं भवती गर्भधारणं कृतवती। अस्य समयस्य प्रभावेण भवत्याः गर्भे द्वौ असुरौ प्रविष्टौ, तौ पुनः उत्पद्येते, ताभ्यां जगतः पीडा भवति इति सर्वमपि सः तत्र आवेदयति। अत्यन्तं खिन्ना भवति सा एकमेव विषयं प्रार्थयते, तयोः मम पुत्रयोः वधः अवश्यं भविष्यति, यतः तौ असुरौ, किन्तु तयोः वधः ब्राह्मणस्य शापात् न भवेत्। यतः यस्य कस्यचन पुरुषस्य कृते ब्राह्मणस्य शापः भवति चेत्, यदि सः मृतः सन् नरकं प्रति गच्छति, नरकस्थाः जनाः अपि तं न स्पृशन्ति। सः चौर्यं कृत्वा वा अथवा वधं कृत्वा वा यङ्कमपि दोषं कृत्वा नरकं प्रविशेन्नाम नरकस्थाः जनाः तं स्पृशन्ति। किन्तु यः कश्चन पुरुषः ब्राह्मणशापेन मृतश्चेत्, सः यदि नरकं प्रति गच्छति, नरकस्थाः जनाः तेन साकं वार्तालापं न कुर्वन्ति। अयं महान् दुष्टः अस्ति इति कारणे। अतः ब्राह्मणानां शापेन अनयोः वधः मा भवेत्। तदा कश्यपः कथयति, अनयोः वधः ब्राह्मणस्य शापात् न भवति, साक्षात् भगवान् एव एतौ असुरौ संहरति। किन्तु सन्तोषस्य विषयः अपरः कश्चन वर्तते। एतौ उभौ अपि असुरौ अत्यन्तं दुष्टौ, जगतः पीडा प्रदायकौ, तथापि अनयोः तत्र एतदनन्तरं पुनः भवतः पौत्रः, पुत्रयोस्तु स्थितिः ईदृशी अस्ति, भवत्याः यः पौत्रः उत्पद्यते, तेन च पौत्रेण अस्माकं कुलस्य कीर्तिः वर्धते। पुत्रस्यैव च पुत्राणां भविता एकः सतां मतः। अनयोः पुत्रयोः एकस्य पुत्रस्य बहवः पुत्राः भवन्ति, चत्वारः पुत्राः भवन्ति। तेषु चतुर्षु पुत्रेषु एकः सतां मतः भविष्यति, सज्जनानां सम्मतः सः भविष्यति। गायन्ति तद्यशः शुद्धं भगवद्यशसा समं। तद्यशः, तस्य कीर्तिं देवताः अपि स्वलोके प्रशंसन्ति। तादृशः पुरुषः अस्माकं कुले उत्पन्नः भविष्यति इति वार्तां श्रुत्वा दितिः अत्यन्तं हृष्टा भवति। तथापि सा न प्रसूते, गर्भं तथैव धत्ते। यतः अस्मात् गर्भात् असुरौ उत्पद्येते खलु, तर्हि आभ्याम् असुराभ्यां जगतः पीडा जायते इति शङ्कमाना दितिः दधार वर्षाणि शतं वर्षाणि, शतवर्षपर्यन्तम् अपि गर्भधारणं तथैव करोति। सः गर्भः अत्यन्तं प्रवृद्धः, सर्वत्र तेन च गर्भेण अंधकारः व्याप्तः आसीत्। तदा ब्रह्मादय सर्वेपि देवाः चतुर्मुख ब्रह्माणं शरणं जग्मुः। तदा चतुर्मुखः
ब्रह्मा कथयति एतौ असुरौ तथापि विष्णुभक्तौ यौ इदानीं दितेः गर्भं प्रविष्टौ तौ असुरौ तथापि भगवतः सेवकौ द्वारपालकौ स्तः जयः विजयः इति अनयोः नाम यदा सनकादयः ऋषयः भगवन्तं द्रष्टुं वैकुण्ठ द्वारं प्रति आगताः तदा सनकादयः एताभ्यां तत्र प्रतिरुद्धाः तदा क्रुद्धाः सनकादयः तौ अशपन् भवन्तौ असुरकुले उत्पन्नौ स्याताम् तर्हि मुनीनां शापम् अनुसृत्य तौ इदानीम् असुरौ जातौ एवं रीत्या त्रिषु जन्मसु तौ जयविजयौ भगवतः द्वारपालकौ असुरौ भवतः भगवान् महाविष्णुः मुनीनां सनकादीनां शापम् अन्यथा कर्तुं समर्थः अपि सः तं शापम् अनुमनुते इति कारणेन तौ शापग्रस्तौ भूत्वा इदानीं दितेः गर्भं प्रविष्टौ इति पूर्ववृत्तान्तं कथयति तदनन्तरं सर्वेपि देवाः आगत्य दितिं प्रार्थयन्ते तदा दितिः प्रसूते दितेः गर्भात् हिरण्याक्षः हिरण्यकशिपुः इति द्वौ असुरौ उत्पद्येते तत्र च यः अनुजः हिरण्याक्षः अस्ति सः इमां भूमिं समुद्रे निमज्जयामास तदा वराहः तस्य गले स्वमुष्टिना संताड्य तस्य हिरण्याक्षस्य संहारं कृतवान् भूमिम् उद्धृत्य पुनः स्वस्थाने स्थापयामास अतः एव अस्य देवस्य भूवराहः इति नाम अपि च स एव वराहः यज्ञसामग्रीः अपि उत्पादयामास तस्य रोमभ्यः दर्भाः उत्पद्यन्ते तस्य स्वेदात् तिलाः उत्पद्यन्ते स्रुवौ च तस्य देहादेव समिधः इत्यादयः अतः तस्य नाम यज्ञवराहः इत्यपि भगवतः श्रीहरेः नाम प्रसिद्धमस्ति तत्तादृशस्य वराहस्य अवतार कथां श्रावयन् अहम् अद्यतनां कक्षाम् अत्रैव समापयामि भगवद्भक्तेभ्यः भवद्भ्यः सर्वेभ्योऽपि भूरिशः धन्यवादान् वितरामि पुनः श्वः मिलामः श्वः किञ्चित् विशिष्टं व्याख्यानम् अस्ति श्वः 7:00 विष्णुपद महापात्रः महोदयः लाल बहदूर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये न्यायशास्त्र प्राध्यापकः अस्ति योऽयं विश्वविद्यालयः नवदेहल्यां विराजते तत्र प्राध्यापकरूपेण कार्यं कुर्वाणः अयं विष्णुपद महापात्र महोदयः सांख्य वेदान्तयोः तत्त्वं भागवतीयम् इति अस्मिन् विषये विशिष्टं व्याख्यानं करोति पुनः तस्मिन् कार्यक्रमे भवतां समेषां स्वागतं व्याहरन् अद्यतनीयाम् इमां कक्ष्याम् अत्रैव समापयामि सर्वेभ्योऽपि भूरिशः नमस्काराः नमो नमः।